नमो पित्रे जन्मधात्रे सर्वदेवामयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमो सदा अशतोषाय शिवरूपाय ते नमः। सदा अपराधक्षमिने सुखाय सुखदाय च दुर्लभं मनुष्यम् इदं येन लब्धं मया वपुः सम्भवानीयं धर्म अर्धे तस्मै पित्रे नमो नमः। तीर्थस्नानतपो होमा जपादि यस्य दर्शनम् महागुरोश्च गुरवे तस्मै पित्रे नमो नमः।